अपवित्रपवित्रो वा सर्वावस्थान् गतो अपवित्रपवित्रो वा सर्वावस्थान् गतोऽपि वा यस्मादिति पुण्डरीकाक्षन्नबाह्य सबाह्यान्तरः शुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्य स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रदर्भैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयातरणल्नगदा शङ्खपाणिर्मुकुन्दः। भूपादौ यस्य नाभिव्यदसुनीलश्चन्द्रसूर्यौ च नेत्रे कर्णावासः शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्तं यस्य विश्वं सुरनरकगगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते। ఇది విష్ణు సహస్రనామంలోని ధ్యాన శ్లోకాలు. విష్ణు సహస్రం చదివే ముందు ఈ ధ్యాన శ్లోకాలు చదువుతారు అందరూ.